नमोऽस्मि यस्यानुभावमखिलसुरसारवेगम् अज्ञानमणिनिधिशनं तं व्याससूनो भयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरये योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वदाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणानमो भगवते पुरुषाय तुभ्यं नमोऽस्तु ते महायोगिन् प्रपन्नमधुशातिमां यदा तच्चरणाम्भोजे दधिशारणवाहिनी स्मिते सकलकल्याण भाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं मनसो वृत्तयो नस्तु कृष्णपादाम्बुजाशय वचो विरायणे नाम्ना नायं तत्रगुणादिषु कर्मभिर्गम्यमाणानां यत्र काशीश्वरेश्वरः मङ्गलाचरितैकानि रवीन्द्रकृष्णईश्वरे भवे भवे यदासक्ति पादयोधमजायते तदा पुरुषदेवेश नाथस्त्वन्नायक प्रभो नाम संकीर्तनं यस्य सर्वभावप्रणाशनः प्रणामो दुःखशमनः तं नमामि हरिं बुद्धिर्बलं यशोधैर्यं यद्वयत्तमरोगरा अजाड्यं वाक्पटुत्वं च सर्वं स्मरणात्